नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणं किष्किन्धाकाण्डं पञ्चमः सर्गः। सुग्रीवसख्यं। ऋष्यमूकात्तु हनुमान् गत्वा तं मलयं गिरिम् आचचक्षे तदा वीरौ कपिराजाय राघवौ। अयं रामो महाप्राज्ञः सम्प्राप्तो दृढविक्रमः लक्ष्मणेन सह भ्रात्रा रामोऽयं सत्यविक्रमः। इक्ष्वाकूणां कुले जातः रामो दशरथात्मजः धर्मे च निरतश्चैव पितुर्निर्देशपालकः। राजसूयाश्वमेधै च वह्निर्येनाभितर्पितः दक्षिणा च ततोऽसृष्टाः गावः शतसहस्रशः। तपसा सत्यवाक्येन वसुधायेन पालिता स्त्रीहेतोस्तस्य पुत्रोऽयं रामोरण्यं समागतः। तस्यास्य वसतोरण्ये नियतस्य महात्मनः रावणेन हृता भार्या सत्त्वां शरणमागतः। भवदा सख्यकामौ तौ भ्रातरौ रामलक्ष्मणौ प्रतिगृह्यार्चयस्वैतौ पूजनीयतमावुपौ। श्रुत्वा हनुमतो वाक्यं सुग्रीवो हृष्टमानसः भयं स राघवोद्घोरं प्रजहौ विगतज्वरः। सकृत्वा मानुषं रूपं सुग्रीवप्लवगर्षभः दर्शनीयतमो भूत्वा प्रीत्या प्रोवाच राघवं। भवान् धर्मविनीतश्च विक्रान्तः सर्ववत्सलः आख्याता वायुपुत्रेण तत्त्वतो मे भवद्गुणाः। तन्ममैवैष सत्कारः लाभश्चैवोत्तमप्रभो यत्त्वमिच्छसि सौहार्दं वानरेण मया सह। रोचते यदि वा सख्यं बाहुरेष प्रसारितः गृह्यतां पाणिना पाणिः मर्यादा बध्यतां ध्रुवाम्। एतत्तु वचनं श्रुत्वा सुग्रीवेण सुभाषितं स प्रहृष्टमनाहस्तं पीडयामास पाणिना हृद्यं सौहृदमालम्ब्य पर्यश्वजदपीडितं। ततो हनुमान् सन्त्यज्य भिक्षुरूपमरिन्दमः काष्ठयोस्वेन रूपेण जनयामास पावकं दीप्यमानं ततो वह्निं पुष्पैरभ्यर्च्य सत्कृतं। तयोर्मध्ये च सुप्रीतः निदते सुसमाहितः तदोऽग्निं दीप्यमानं तौ चक्रतुच्च प्रदक्षिणं। सुग्रीवो राघवश्चैव वयस्यत्वमुपागतौ ततः सुप्रीतमनसौ तावुभौ हरिराघवम्। अन्योन्यम् अभिवीक्षन्तौ न तृप्तिम् अभिजग्मधुः त्वं वयस्योऽसि मे हृत्यः ह्येहं दुःखं सुखं च नौ। सुग्रीवं राघवो वाक्यम् इत्युवाच प्रहृष्टवन्। ततः स पर्णबहुलां चित्वा शाखां सुपुष्पितां सालस्यास्तीर्य सुग्रीवः निशसाद स राघवः। लक्ष्मणायात संहृष्टः हनुमान् प्लवगर्षभः शाखां चन्दनवृक्षस्य ददौ परमपुष्पितं। ततः प्रहृष्टसुग्रीवः श्लक्ष्णं मधुरया गिरा प्रत्युवाच तदा रामं हर्षव्याकुललोचनः। अहं विनिकृतो राम चरामीह भयार्दितः हृतभार्यो वने त्रस्तः दुर्गमे ददुपाश्रितः। सोऽहं त्रस्तो वने भीतः वसाम्युद्भ्रान्तचेदनः। वालिना निकृतो भ्रात्रा
कृतवैरश्च राघव बालिनो मे महाभाग भयार्तस्याभयं कुरु कर्तुमर्हसि काकुस्थ भयं मे न भवेद्यथा एवमुक्तस्तु तेजस्वी धर्मज्ञो धर्मवत्सलः प्रत्यभाषद काकुत्स्थः सुग्रीवं प्रहसन्निव उपकारफलं मित्रं विदितं मे महाकपे बालिनं तं वदिष्यामि तव भार्यापहारिणम् अमोघा सूर्यसङ्काशाः ममैते निशिताशराः तस्मिन् वालिनि दुर्वृत्ते निपतिष्यन्ति वेगिताः कङ्कपत्रप्रतिच्छन्नाः महेन्द्राशनिसन्निभाः धीष्णाग्रा ऋजुपर्वाणः सरोषा भुजगा इव तमद्य वालिनं पश्य क्रूरैराशीविशोपमैः शरैर्विनिहतं भूमौ विकीर्णमिव पर्वतं स तु तद्वचनं श्रुत्वा राघवस्यात्मनो हितं सुग्रीव परमप्रीतः सुमहद्वाक्यमब्रवीत् तव प्रसादेन नृसिंह राघव प्रियां च राज्यं च समाप्नुयामहं तथा कुरु त्वं नरदेव वैरिणं यथा न हिंस्याक्ष पुनर्ममाग्रजम् सीता कबीन्द्रक्षणदाचराणां राजीवहेमज्वलनोपमानि सुग्रीव राम प्रणय प्रसंगे वामानि नेत्राणि समं स्फुरन्ति। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे सुग्रीवसख्यं नाम पंचमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।